इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः दिव्यानंद झा। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना देशस्य प्रथम क्रीडनक मेलायाः शुभारम्भो विहितः। क्रीडनक मेलेयं आत्मनिर्भर भारतस्य निर्माणे महत्वपूर्णः पदक्षेपः अस्ति इत्यपि श्रीमोदिना प्रतिपादितम्। अमुना अत्रैव भारतीय क्रीडनक निर्मातृभ्यः समाकारितं यन्निर्मातारः पर्यावरणस्य बालमनोविज्ञानस्य च अनुकूलं क्रीडनकानि निर्मापयेयुः इति। पश्चिम बंग, असम, तमिलनाडु, केरल, पुदुच्चेरीषु विधानसभा निर्वाचनानि मार्च मासस्य 27 दिनांके अपि च एप्रिल मासस्य 29 दिनांके भविष्यन्ति। सर्वत्रापि नैर्वाचनिक क्षेत्रेषु आचार संहिता प्रवर्तितास्ति। देशे लाभार्थिभ्यः अद्यावधि 42 लक्षाधिकैककोटितोऽप्यधिकानि सूच्यौषधानि प्रदत्तानि। प्रधानमन्त्री नरेन्द्र मोदी श्वः प्रातः 11 वादने आकाशवाण्याः मन की बात इति कार्यक्रमे स्वीयं मनोगतं प्रकाशयिष्यति। अपि च अद्य समग्रेऽपि देशे सन्त रविदासस्य जयन्ती सोल्लासम् आमान्यते। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य सङ्कल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिक दौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्रिणा नरेन्द्र मोदिना देशस्य प्रथम क्रीडनक मेलायाः शुभारम्भो विहितः। असौ अद्य भारत क्रीडनक मेलां दृश्य श्रव्य प्रणाल्या उद्घाटयन् प्रतिपादितवान् यत् मेलेयं आत्मनिर्भर भारतस्य निर्माणे अपि च देशस्य पुरातन परम्परायाः आधारस्थापन दिशि महत्वपूर्णः पदक्षेपः अस्ति। अत्रावसरे श्रीमोदिना एतदपि उक्तं यत् भारतस्य क्रीडनकानि अन्येषाम् अपेक्षया अल्पमूल्ययुतानि, पर्यावरणानुकूलोत्पादैः च विनिर्मितानि सन्ति। अत्रैव भारतीय क्रीडनक निर्मातृभ्यः समाकारितं यन्निर्मातारः पर्यावरणस्य बालमनोविज्ञानस्य च अनुकूलं क्रीडनकानि निर्मापयेयुः इति। तेनोक्तं यत् क्रीडनक मेला न केवलं व्यापारस्य, आर्थिक गतिविधेः च आधारं संस्थापयति, अपितु देशस्य प्राचीनकालिक क्रीडनक सम्बद्ध संस्कृतेः आधारप्रदानस्य आयोजनमपि वर्तते। श्रीमोदिना अवसरेऽस्मिन् प्रतिपादितं यत् देशवासिभिः अत्र प्रसंगे सिन्धुघाटी अपि च मोहनजोदाड़ो सभ्यतायाः क्रीडनकानाम् उपरि अनुसन्धानं कृतमस्ति। क्रीडनकानि शिशूनाम् अधिगम प्रक्रियायां महत्वपूर्णां भूमिकां निर्वहन्ति इत्यपि प्रधानमन्त्रिणा प्रोक्तम्। तेन विज्ञापितं यत् ग्रन्थेषु भगवतः श्रीरामस्य नैकविध क्रीडनकानाम् उल्लेखः प्राप्यते। पश्चिम बंग, असम, तमिलनाडु, केरल, पुदुच्चेरीषु विधानसभा निर्वाचनानि मार्च मासस्य 27 दिनांके अपि च एप्रिल मासस्य 29 दिनांके भविष्यन्ति। मतगणना मई मासस्य 2 दिनांके भविष्यति। सूचनेयं ह्यो मुख्य निर्वाचनाधिकारिणा सुनील अरोड़ा वर्येण नवदिल्ल्यां प्रदत्ता। केन्द्रीय स्वास्थ्य मन्त्रालयेन प्रोक्तं यत् देशे लाभार्थिभ्यः अद्यावधि 42 लक्षाधिकैककोटितोऽप्यधिकानि सूच्यौषधानि प्रदत्तानि। विगतासु 24 होरासु 69,000 7 स्वास्थ्य विभाग सम्बद्ध कार्यकर्तृभ्यः इदं सूच्यौषधं प्रदत्तम्। अत्रान्तरे कोरोना स्वास्थ्यमितिः प्रवर्ध्य 97.4% सञ्जातास्ति। विगते अहोरात्रावधौ 12,000 जनाः स्वास्थ्यलाभम् आप्तवन्तः, अपि च 16,000 अभिनवनूतनानि कोरोना प्रकरणानि समक्षमागतानि। देशस्य केषुचित् भागेषु कोरोना प्रकरणेषु वृद्धिम् अभिलक्ष्य
केन्द्रीय मन्त्रिमण्डलस्य सचिवेन राजीव गौबावर्येण राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च सूचितं यत् ते कोरोना विषयक शिथिलताम् अभिलक्ष्य सावहिताः भवेयुः अपि च एतत् सम्बद्धं समुचित व्यवहारं समाचरेयुः। अमुना अद्य समीक्षोपवेशनावसरे कोरोना संक्रमण विस्तारं न्यूनीकर्तुं नैके परामर्शाः राज्येभ्यः प्रदत्ताः। गृह सचिवेन अजय भल्लावर्येण राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च प्रोक्तं यत् कोविड महामार्याः दूरीकरणार्थं ते सावहितं कठोर निर्देशानां पालनं कुर्युः इति। अमुना मार्च मासस्य अन्तिमं दिनं यावत् कोविड महामार्याः दिशानिर्देशानाम् अनुपालनाज्ञायाः अग्रेसारणानन्तरं राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च पत्रं विलिखितम्। अत्र अवधेयास्पदमस्ति यत् सर्वत्रापि नैर्वाचनिक क्षेत्रेषु आचार संहिता प्रवर्तितास्ति। संस्कृत वार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः प्रातः 11 वादने आकाशवाण्याः मन की बात कार्यक्रमे स्वीयं मनोगतं प्रकाशयिष्यति। मासिकस्य श्रव्य कार्यक्रमस्य इदं 74तमं संस्करणं भविष्यति। आकाशवाण्याः दूरदर्शनस्य च सर्वाभिः प्रवाहिनीभिः अस्य प्रसारणं भविष्यति। कार्यक्रममिमं www.newsonair.com इति अस्मदीये अन्तर्जालस्थानके न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे आकाशवाणी दूरदर्शन प्रधानमन्त्री कार्यालय सूचना प्रसारण मन्त्रालयानाम् आधिकारिक यूट्यूब वाहिन्यां च श्रोतुं शक्ष्यते। अद्य समग्रेऽपि देशे सन्त रविदास जयन्ती सोल्लासम् आमान्यते। सन्त रविदासस्य विचाराणां भारतीय संस्कृतौ अपि च विशेषतया उत्तर भारते व्यापक प्रभावो वर्तते। अयं हि भक्त्यान्दोलनस्य प्रमुखः अनुयायी अवर्तत। अनेन जातिप्रथां शमयितुम् अभूतपूर्वाः प्रयासाः विहिताः। असौ सन्त कबीरदासस्य समकालिकः आसीत् अपि च मीराबाई एतस्य प्रमुखा शिष्या अवर्तत। रविदासस्य अनुयायिभ्यः अस्य जयन्त्युत्सवः विशेष महत्त्वम् आदधाति। अपि च सिख धर्मस्योपरि सन्त रविदासस्य मुख्य प्रभावः दरीदृश्यते। एतस्य 40 कविताः सिख धर्मस्य आदिग्रन्थे सम्मिलिताः सन्ति। भारत बांग्लादेशाभ्यां सुरक्षा सीमा सम्बद्ध प्रकरणेषु परस्पर सहयोगं भूयोऽप्यधिकं विस्तारयितुम् अपि च सुदृढीकर्तुं पुनः स्वप्रतिबद्धता स्वीकृता। अवधेयास्पदमस्ति यत् भारत बांग्लादेशयोर्मध्ये अद्य 29तमं गृह सचिवस्तरीयम् उपवेशनं सम्पन्नम्। एतद्धि बांग्लादेश मुक्तियुद्धस्य 50 वर्षस्य अपि च राजनैतिक सम्बन्ध स्थापनस्य मुजीब बारशो इत्यस्य पृष्ठभूमेः समुपलक्ष्य समायोजितमासीत्। अस्योपवेशनस्य भारतीय नेतृत्वं गृह सचिवेन अजय कुमार भल्लावर्येण बांग्लादेशस्य प्रातिनिध्यत्वं सामाजिक सुरक्षा विभागस्य सचिवेन मुस्तफा कमालुद्दीन इत्याख्येन विहितम्। अन्ते मुख्यवार्ताः पुनरेकदा। प्रधानमन्त्रिणा नरेन्द्र मोदिना देशस्य प्रथम क्रीडनक मेलायाः शुभारम्भो विहितः। क्रीडनक मेलेयम् आत्मनिर्भर भारतस्य निर्माणे महत्वपूर्णः पदक्षेपः अस्ति इत्यपि श्रीमोदिना प्रतिपादितम्। पश्चिम बंग असम तमिलनाडु केरल पुदुच्चेरीषु विधानसभा निर्वाचनानि मार्च मासस्य 27 दिनांके अपि च एप्रिल मासस्य 29 दिनांके भविष्यन्ति। देशे लाभार्थिभ्यः अद्यावधि 42 लक्षाधिकैककोटितोऽप्यधिकानि सूच्यौषधानि प्रदत्तानि। अपि च प्रधानमन्त्री श्वः 11 वादने मन की बात कार्यक्रमे स्वीयं